ओम नमो भगवते वासुदेवाय। अथ द्वितीयोऽध्यायः। संजय उवाच तं तथा कृपयाविष्ट अश्रुपूर्णाकुलेक्षणं विसन्दन्तमिदं वाक्यमुवाच मधुसूदन। श्रीभगवानुवाच कुतस्त्वाकस्मिलमिदं विषमे समुपस्थितम् अनार्यजुष्टम् अस्वर्ग्य अकीर्तिं कर अर्जुनं कैर्बल्यमस्मगमः पार्थ नैतत्त्वयुपपद्यते क्षुद्रं हृदं दौर्बल्यं तक्तोत्तिष्ठ परं तप। अर्जुन उवाच कथं भीष्ममहं सङ्ख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हा वरिसूदन। गुरून् हन्त्वा हि महानुभावा श्रेयं भोक्तुं भक्ष्यमपैह लोके हत्वार्थकामास्तु गुरूनिहेव भुञ्जीय भोगान् रुधिरप्रदिग्धान् नेचेतदुग्धपर्तरिणो गरीयो यद्वा जयेम यदि वा नो जयेयुः यानेव हत्वा न जिजीविषामः स्तेव स्थिताः प्रमुखे धार्तराष्ट्रा कार्पण्यदोषो प्रहत स्वभावः पृच्छामि त्वां धर्मसम्मूढचेता यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तस्येऽहं साधि मां त्वां प्रपन्नं न हि प्रपश्यामि ममापमनुद्या चेचोकमुच्छोषणमेन्द्रियाणां अवाप्य भूमा वसुपत्नमृद्धं राज्यं सुराणामपि चाधिपत्यं। सञ्जय उवाच एवमुक्त्वा हृषीकेशं गुडाकेशः परं तप न योत्स इति गोविन्दमुक्त्वा तूष्णीं बभूवः। तमुवाच हृषीकेश प्रसहन्नेव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः। श्रीभगवानुवाच अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे गतासु न गतासूंश्च नानुशोचन्ति पण्डिता न त्वेवाह जातुं नाशं न त्वं नेमे जनाधिपा न चैव न भविष्यामः सर्वे वयमतः परम्। देहेनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिर्धीरस्तत्र न मुह्यति मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदा आगमापायिनो अनित्यास्त्यान्त्यशिक्षस्व भारतः यं हि न व्यथयन्ते ते पुरुषर्भसभ समदुःखसुखं धीरं सोऽमृतत्वाय कल्पते नासतो विद्यते भावो न भावो विद्यते सतः उभयोरपि दृष्टो अन्ततत्त्वयोस्तत्त्वदर्शिभिः अविनाशी तु तद्विद्धि येन सर्वमिदं ततः विनाशमव्ययस्यस्य न कञ्चित् कर्तुमर्हसि अन्तवन्त इमे देहा नित्यसोक्ता शरीरिणः अनाशिनोऽप्ययस्य तस्माद्दृश्यस्व भारत य एनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तो न विजानीयो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः अजो नित्यशाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदाविनाशिनं नित्यं य एव एनमजमव्ययं कथं स पुरुषः पार्थ किं घातयति हन्तिकम् वांसांसि जीर्णानि यथा विहाय
न वा निगृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णा अन्यानि संयाति नवानि देहि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः अच्छेद्यो यद्याह्यो अन्यक्लेद्योऽस्य सोऽस्य एव च नित्यसर्वगतस्थाणुर्लोचयं समासनः अव्यक्तो यचिन्त्यो यः विकार्यो यमुच्यते तस्मादेवं विदित्वेन नानुशोचितुमर्हसि अथ चैनं नित्यजातं नित्यं वा मन्यसेवितं तथापि त्वं महाबाहो नैनं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युर्ध्रुवं जन्म मृतस्य च तस्मादपरिहार्यर्थे न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवना आचार्यवत् पश्यति कश्चिदेन आचार्यवद्वदति तथैव चान्यः आश्चर्यवचनेन मन्यः शृणोति श्रुत्वाप्येन द्वेद न चैव कश्चित् देहि नित्यबध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चावेक्ष्य न विकम्पतुमर्हसि धर्म्याधियुद्धये चेयन्य यत् क्षत्रियस्य न विद्यते यदृश्या चोपपन्नं स्वर्गद्वारमुपावृतं सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम् अथ चैत्त्वमिमं धर्म्य सङ्ग्रामं न करिष्यसि ततः स्वधर्मकीर्ति च हित्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययाम् सम्भववितस्य चाकीर्ति मरणार्धनिरीच्यते भयाद्रनादुपरक्तं मत्स्यन्ते त्वां महारथा येषां च त्वं बहुमतो भूत्वा यास्यसि लाघवम् अवाच वादांश्च बहुन वदिष्यन्ति तवाहिता निन्दन्तस्त्व सामर्थ्य ततो दुःखतरं नु किम् हतो वा प्राप्स्यसि स्वर्ग जित्वा वा मोक्ष्यसे महीम् तस्मादुष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभो जयाजयो ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि येषां ते अभिहितां सांख्ये बुद्धिर्योगे त्विमां चिनु बुद्ध्या युक्तो ययाय पार्थ कर्मबन्धं प्रहास्यसि नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिर्रेकेह कुरु नन्दन बहुशाखा हन्यन्ताश्च बुद्धयो व्यवसायिनां यामिमां पुष्पितां वाचं प्रवदन्त्यभिपश्चितः वेदवादरताः पार्थ नान्यदस्तीति वादिनः कामात्मानः स्वर्गपरा जन्मकर्मफलप्रदां क्रियाविशेषबहुला भोगेश्वर्यगतिं प्रति भोगेश्वर्यप्रसक्तानां तया प्रहृतचेतसां व्यवसायात्मिका बुद्धि समाधौ न विधीयते त्रैगुण्यविषया वेदा निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसंस्थो निर्योगक्षेम आत्मवान् यावानर्थ उपदाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः
कर्मण्येवाभिविकारस्ते मा खले फलेषु कदाचन मा कर्मफलहेतुर्भुर्भूं ते सङ्गोऽस्त्वकर्मणि योगस्थ कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्धयो समो भूत्वा समत्वं योग उच्यते दूरेण ह्यवरं कर्म बुद्धियोगात् धनञ्जय बुद्धौ शरणमगच्छ कृपणा फलहेतव बुद्धियुक्तं जहातीह उभे सुकृतदुष्कृते तस्माद्योगाय युज्यस्व योगं कर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ता पदं गच्छन्तः नामयम् यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यसि तथा भ्रन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्ना ते यदा स्थायस्ति निश्चला समाधावचला बुद्धिस्तदा योगमवाप्स्यसि अर्जुन उवाच स्थितिप्रज्ञस्य का भाषा समाधितस्य केशव स्थितिं किं प्रभासेत किमासीत व्रजेत किं श्रीभगवानुवाच प्रजहाति यदा कस्मान् सर्वान् पार्थमनोगतान् आत्मन्वेवात्मना तुष्टः स्थितिप्रज्ञस्य दोच्यते दुःखे स्वनुद्विग्नमना सुखेषु विगतस्पृहः वीतरागभयक्रोधः स्थितिधीर्मुनिरुच्यते यः सर्वत्रानभिस्नेहः तस्य प्राप्तस्य शुभाशुभं नाभिदन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहर्ते चायं कूर्मोऽङ्गानीव सर्वश इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता विषयानि विनिर्वर्तन्ते निहारारस्य देहिनः रसवर्जरसोऽप्यस्य परं दृष्ट्वा निवर्तते यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत् मत्पर वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः सङ्गस्ते पुषुपजायते सङ्गात् संजायते कामः कामात् क्रोधो अभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिसम्भ्रासः बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेषवियुक्तेस्तु विषयानिन्द्रियैश्चरन् आत्मवश्यैर्विधेयात्मा प्रसाद अधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्यासु बुद्धिपर्यवतिष्ठिते नास्ति बुद्धिर्युक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्तिर्शान्तस्य कुतः सुखम् इन्द्रियाणां हि चरतां यन्मनोनुपीड्यते तदस्य हर्तिं प्रज्ञां वायुर्नाम विवां भवसि तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जागर्ति संयमी यस्यां जागृति भूतानि सा निशा पश्यतो मुनेः आपूर्यमान अचलं प्रतिष्ठं समुद्रमापः प्रविशन्ति यद्वत् तद्वत् कामाम्यं प्रविशन्ति सर्वे स शान्ति आप्नोति न कामकामी विहारकामन्यः सर्वान् पुमांश्चरति निष्परः निर्ममो निरहङ्कारः
स शान्तिम् अधिगच्छति। येषां ब्राह्मे स्थितिः पार्थ नैनापाप्य विमुह्यति। स्थित्वा वस्यामन्तकाले अपि ब्रह्मनिर्माणमृच्छति। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे सांख्ययोगो नाम द्वितीयोऽध्यायः। श्रीकृष्णार्पणमस्तु।